यस्मात् सर्वमिदं प्रपञ्चसहितं माया जगत् जायते यस्मिन् तिष्ठति चान्ति चान्तसमहेः कल्पानुकल्पे मुनः। जं धत्वा मुनयोः समाधिसमितवोः शुद्धो वियत् सन्निभं तं वन्दे पुरुषोत्तमममाख्यकमलं नित्यं विभुः निश्चलम्। ॐ मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षं मङ्गलं पुरुषोत्तमः। माधवो माधवो वाक्यं माधवो माधवो हरिः स्मरन्ति साधवा नित्यं सर्वकार्येषु माधवम्। ॐ श्रीं परमात्मने नमः। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां मादिभूताय भुप्रते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्माणि शेषेण पावनानि च सर्वशः युधिष्ठिरः सान्तनेवं पुनरेवाम्भवास्यत। श्रीयुधिष्ठिरोवाच किमेकं दैवतं लोके किं व्यापेकं परायणं स्तुवन्तं कः कर्मचन्तु प्राप्नुयुः मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपञ्चुते जन्तु जन्म संसारबन्धनात्। श्रीभीष्मोवाच जगत्प्रभुदेवदेवं मनन्तं पुरुषोत्तमं स्तवनामं सहस्रेणं पुरुषः सततो स्थितः। त्वमेवं चार्जया नित्यं भक्त्यां पुरुषमव्ययम् धियायनुस्तवमानस्य जयमानस्त्वमेव च। अनादिनिधनं विष्णु सर्वलोको महेश्वरं लोकाध्यक्षोऽस्तु वन्नित्यं सर्वदुःखातिगो भवे। ब्रह्मण्यो सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथ महतभूतं सर्वभूतो भवद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिको तमो मतः। यद्भक्त्यां पुण्डरीकाख्यं स्तवरैचो नरः सदा। परमञ्जो महत्तेजो परमञ्जो महत्तपः परमञ्जो महद्ब्रह्म परमञ्जः परायणम्। पवित्राणां पवित्रं च मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां व्यव्ययोः पिताः। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकं प्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रमे शृणु पापं भयापहम्। जानी नामानि गौणानि विख्यातानि महात्मनः। ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ अस्य श्रीविष्णुदिव्यं सहस्रनामस्तोत्रमन्त्रस्य श्रीभगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः श्रीसर्वशक्तिमत्पुरुषोत्तमश्रीजगन्नाथदेवस्य चरणारविन्दप्रीतये कीर्तने विनियोगः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघं वर्णं शुभाङ्गं लक्ष्मीर्कान्तं कमलनयनं योगिर्विद्यानगम्यं वन्देर्विष्णोर्भवभयहरं सर्वलोकैकनाथम्। शशङ्खचक्रं सकिरीटकुण्डलं सवीतवस्त्रं सरसीहरक्षणं संहारवक्ष्यं स्थलकौस्तुभाश्रियं नमामि विष्णुं शिरसां चतुर्भुजम्। ॐ विश्वं विष्णु वषट्कारो भूतभव्यो भवत्प्रभु भूतकृतभूतभवो भावो भूतात्मा भूतभावनः पूतात्मां परमात्मां च मुक्तानां परमां गतिः। अव्ययः पुरुषो साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगं विदां नेता प्रधानं पुरुषेश्वरः। नारसिंहः वपु श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्ताणु भूताधिनिधरं वयः। सम्भवो भावनुर्भरता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्पराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरोत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनस्त्वष्ट्वा स्तविष्ठाः स्तविरो ध्रुवः अग्राह्यः शाश्वतः कृष्ण लोहिताक्षः प्रतर्दनः। प्रभूतस्त्रेकोकधामं पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यो गर्भभूगर्भो माधवो मधुसूदनः। ईश्वरं विक्रमी ध्वनि मेधावी विक्रमः क्रमः। अनुर्तामं दुराधरसः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शरमं विश्वरेतः प्रजाभवः। अहः शम्भोश्चरो व्याळः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धे सर्वादुरच्युतः। वृषाकापीरमय्यात्मा सर्वः योगः विनिःसृतः। वसुर्वासुर्मनः सत्यः समात्मा समतः समः। अमोघः पुण्डरीकाक्ष वृषकर्मा वृषाकृतिः। रुद्रबाहुशिरा बभ्रो विश्वयोनिः शुचिस्रवाः। अमृतः श्वासतः स्थाणु वरारोहो महातपाः। सर्वगः सर्वविधिभानु विश्वक्सेनो जनार्दनः। वेदो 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 व्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षो कृताकृतः। चतुरात्मा चतुर्व्यूहो चतुर्द्रष्टः चतुर्भुजः। भ्राजिष्णुं भोजनं भुक्ता सहिष्णुं जगदादिजः। अनोघः विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रः वामनः पार्श्वो रमोघः शुचिरर्जितः। अतीन्द्रः सङ्ग्रहः सरङ्गो धृतात्मा नियमो यमः। वेद्यो वैद्यो सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धि महावीर्यो महाशक्ति महाद्युतिः। अनिर्देश्यो वपुः श्रीमान् मयात्मा महादिधृक्। महेश्वासो महिर्भरता शिर्निवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्द गोविन्दां पतिः। मरेरचिरदमनर्हंसः सुपर्णं भुजगोत्तमः। हिरण्यो नाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्यः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजोः दुर्मः सणसस्ता वृषोतात्मा सुरारिहाम्। गुरुर्गुरुर्तमो धाम सत्यः सत्यं पराक्रमः। निमिषो नमिषः सग्री वाचस्पतिरुदारधिः। अग्रणी ग्रामणिः श्रीमान् न्यायो नेता समीरणः। सहस्रामूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृतात्मा सम्पृतः सम्प्रमर्दनः। अहः सम्भूर्तको वर्णि रनीलो धरणिधरः। सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्ववग्विभुः। सदकर्ता सत्कृतुः साधु जह्नो नारायणो नरः। असङ्ख्येयः प्रमेयात्मा विशिष्टाः शिष्टकुशुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदाः सिद्धिसाधनः। वृषाहि वृषभो विष्णु वृषपरवा वृषोदराः। वर्धनं वर्धमानश्च विविक्ताः श्रुतिसागरः। सुभोज दुर्धरो वाग्मी महेन्द्र वसुदो वसुः। नैकारूपः बृहद्रूपः शिफिविष्टः प्रकाशनः। ओजस्तेजः द्युतिधरः प्रकाशात्मा प्रतापनः। रुद्धः षष्ठाक्षरो मन्त्रः चन्द्रांशु भास्करः द्युतिः। अमृतां सुदवभो भानुः ससविन्दुः सुरेश्वरः। औषधं जगतः सेतु सत्यः धर्मः पराक्रमः। भूतभव्यो भवन्नाथः पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामः प्रदः प्रभुः। युगादिकृत युगावरतो नैको मायो महासनः। अदृश्य व्यक्तरूपश्च सहस्राजितनन्तजित्। इष्टविशिष्टः शिष्टेष्टः शिखण्डी नहुषः वृषः। क्रोधः क्रोधकृतकर्ता विश्वो बाहु महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः। अपानिधिरधिष्ठानमप्रमर्तः प्रतिष्ठितः। स्कन्दः स्कन्दोधरो धरजो वरोदौ वायुवाहनः। वासुदेवं बृहतभानु रादिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरः सौरीजनेश्वरः। अनुकूलः सतावरतः पद्मी पद्मः निवेक्षणः। पद्मो नाभोरविन्दाक्षः पद्मः गर्भः शरीरभृत्। महरधिरुर्धवृधात्मा महक्षो गरुडध्वजः। अतुलः सरवो भीमः समयज्ञो हविहरिः। सर्वलक्षणलक्षणो लक्ष्मीवान् समितं जयः। विक्षरो रोहितो मार्गो हेतु दामो दरो सहः। महीधारो महाभागो वेगवान् मितासनः। उद्भवः क्षवणदेवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकरता गहनो गुह। व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। परर्धि परमस्पष्ट तुष्टः पुष्टः सुवेक्षणः। रामो विरामं विरतो मार्गः नेयो नयो नयः। वीरः सकतिमतां श्रेष्ठो धर्मो धर्मो विभुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यो गर्भः शत्रुघ्न व्याप्त व्यायुरदक्षजः। ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः। उग्रः शम्भोश्चरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्ताणु प्रमाणं बीजमव्ययम्। अरथो नरथो महाकोशो महाभोगो महाधनः। अनिर्विर्णः स्तविष्टाभू धर्मजूपो महामखः। नक्षत्र नेमि नक्षत्री क्षमः क्षामः समीहनः। यज्ञो युज्यो महेज्यश्चो कत्रुः सत्रं सताङ्गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमत्तमम्। सुब्रतः सुमुखः सुखमः सुघासाः सुखदः स्रुः। मनोहारः जितक्रोधो वीरः बाहुविदारणः। स्वापनः स्ववसो व्यापी नैकात्मा नैककर्मकृत्। वश्चलो वश्चलो वश्ची रत्नो गर्भो धनेश्वरः। धर्मकुद्धर्मकुद्धर्मी सत्सत्क्षरमक्षरम्। अविज्ञन्ता सहस्रांशु विधाता कृतलक्षणः। गभस्ति नेमिः सत्त्वस्तः सिंहभूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तररघुपतिर्गुप्ता ज्ञानः गम्यः पुरातनः। शरीरं हृदभुद्भुक्ता कपीन्द्रो भूरिदक्षिणः। सोमापमृतपः सोमः पुराजित्पुरुषोत्तमः। विनायो जयः सत्यसन्धो दासः स्वास्वतां पतिः। जीवो विनयता साखी मुकुन्दो अमितविक्रमः। अम्बोनिधिरनन्तात्मा महोदाधिशयन्तकः। अजो महायशोभाव्यः जितामिक्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्याधर्मा त्रिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनिः पतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्दः सुसेनाः कनकाङ्गदी। गुह्यो गभीरगहनो गुप्तश्चक्रः गदाधरः। वेदः सङ्गोजितः कृष्ण दृढः सङ्कर्षणच्युतः। वरुणं वारुणं वृक्षः पुष्पराक्षो महामनः। भगवान् भगवानन्दी वनमाली हलायुधः। आदित्य ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधन्वाखण्डपरशो दारुणं द्रविणप्रदः। दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरुजो निजः। त्रिशामः सामगः साम निर्वाणं भेषजं भिषक्। सन्न्यासः प्रशमः शान्तो निष्ठा शान्तिः परायणम्। शुभाङ्गः शान्तिदा स्रष्टा कुमुदः कुवळेशयः। गोहिता गोपतिर्गुप्ता वृषभाक्षो वृषप्रियः। अनिर्वरति निवृतात्मा संक्षिप्तो क्षेमकृच्छिवः। श्रीवत्साक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः। श्रीदः श्रीसः श्रीनिवासः श्रीनिधि श्रीनिभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः। स्वक्षः स्वङ्ग सतानन्द नन्दिर्योति गणेश्वरः विजितात्मा विधेयात्मा सत्कृति छिन्न संशयः उदीर्णः सर्वतश्चक्षु रनीसः स्वास्वतः स्थिरः भूषयर्भूषणर्भूति विशोकः शोकनाशनः अर्चिषिमान्नचितः कुम्भो विशोधात्मा विशोधनः अनिरुद्धः प्रतिरथः प्रद्युम्नो अमितविक्रमः कालनेमी निहावीरः सौरेशूरः जनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्दस्योर्वपुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मा ब्रह्मो विवर्धनः ब्रह्मवित् ब्राह्मणोर्ब्रह्मी ब्रह्मज्ञो ब्राह्मणः प्रियः महाकर्मो महाकर्मा महातेजा मुहोरगः महाकर्त्रो महाजज्वा महायज्ञो महाहविः स्तव्यः स्तव्यो प्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयता पुण्यः पूर्णं कीर्तिरनामयः मनोजावः तीर्थकारो वसुरेता वसुप्रदः वसुप्रादो वासुदेव वसुर्वासुर्मनाहविः सदगतिः सत्कृति सत्ता सदभूतिः सत्परायणः सूरसेनो जदुश्रेष्ठः सर्निवासः सृजामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरार्था पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकानैकः सवः कङ्की जत्पदं मनमत्तमम् लोकर्बन्धो लोकनाथ माधवो भगतवत्सलः सुवर्णं वर्णहेवाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्य घृताशिरः चलश्चलः अमानी मानदो मान्य लोकस्वामी त्रिलोकधृक् सुमेधा मेधयो धन्यः सत्यमेधाधराधरः तेजभ्रूषादुतिधरः सर्वशस्त्रं भृताम्बरः प्रग्रहो निग्रहो वैग्रो नैकशृङ्गः गदाग्रजः चतुर्मूर्ति चतुर्बाहो चतुर्व्यूहोश्चतुर्गतिः चतुरात्माश्चतुर्भाव चतुर्वेदेकवेदकवात् समावरतो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभ दुर्गमो दुर्ग दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गः सन्तोतः सन्तवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दरत्रनाभः सुलोचनः अर्को वाजः सनः शृङ्गी जयन्तः सर्वविजयी सुवर्णं बिन्दुरक्षेभ्यः सर्ववागीश्वरेश्वरः महाहरदो महागरतो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जनः पावनो नीलः अमृता समृता वपुः सर्वज्ञः सर्वतोमुखः सुल्लभ सुब्रतः सिद्धः शत्रुजित् शत्रुतापनः नग्रोधो दम्बुरा स्वस्तः शाणुरन्ध्रो निषूदनः सहस्रार्चिः सप्तजीवः सप्तेधाः सप्तवाहनः अमृतिरनघोचिन्त्य भयकृद्भयनाशनः। अणुं ब्रूहात्तु शास्त्रोळ गुणाभो निर्गुणा महान्। अध्रुतः स्वधृता श्वासः प्रागवंसो वंशवर्धनः भारकृत्वधितो योगी योगी साहः सर्वकामदः। आश्रमः श्रवणक्षामः सुपर्णं वायुवाहनः धनुर्धारा धनुर्वेद दण्डो दामयतादमः। अपराजितः सर्वसः नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मः परायणः। अभिप्रायः प्रियोः प्रियकृत्प्रीतिवर्धनः। विहाय सद्गतिर्योतिः सुरचिहुद्विभो विभुः। रविर्वीरोचनः सूर्यः सवितारविलोचनः। अनन्तहुतभोक्ता सुखदानैकजोग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात् सनातनं तमः कपिलाः कपिरव्ययाः। स्वस्तिदः स्वस्ति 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 भुक् स्वस्ति दक्षिणः। अरौद्रौ कुण्डली चक्री विक्रम्यं जितशासनः। सद्दातीगः सद्दसाः शिशिराः सर्वरीकरः। अक्रूरः पेसलो दक्षो दक्षिणाः क्षमणाम्बरः। विदत्तामं वीतभयः पुण्यः श्रवणकीर्तनः। उत्तारणं दुष्कर्तृहां पुण्यो दुःस्वप्रणाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तारूपनन्तस्त्रीर्जितमन्युः भयापहः। चतुरास्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिभूर्भवो लक्ष्मी सुवीरो रुचिराङ्गदः। जनो नो जन्म जनमादि भीमो भीमो पराक्रमः। आधारो निलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्प्रथाचारः प्राणदः प्रणवः प्रणः। प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वं विवेकात्मा जन्म मृत्यो जरातिगः। भूर्भुवस्तरस्तारः सविता प्रपितामहः। यज्ञो यज्ञो प्रतिजज्वा यज्ञाज्ञो यज्ञवाहनः। यज्ञभृज्यज्ञकृज्यज्ञी यज्ञभुग्यज्ञसाधनः। यज्ञातकृतयज्ञगुह्य मरणमरणादएव च। आत्मयोनिः स्वयं जात वैखानः सामगायनः। देवकीनन्दनः स्रष्टा क्षितिसाः पापनाशनः। शङ्खभृगनन्दकी चक्री सारङ्गं धन्वा गदाधरः। रथाङ्गपाणिरक्षेभ्यः सर्वप्रहारणायुधः। सर्वप्रहारणायुधः ॐ नमः इति। जायीदं कीर्तनय्यस्य केशवस्यो महात्मनः। नाम्नां सहस्रनित्यानां शेषेणं परिकीर्तये। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपः कुमाराय गोविन्दाय नमो नमः।